इयम् आकाशवाणी। भवन्तः शृण्वन्ति आकाशवाण्याः संस्कृतसौरभ इति कार्यक्रमम्। अद्य अस्माभिः सह वर्तन्ते दिल्लीविश्वविद्यालयस्य हिन्दूमहाविद्यालयस्य संस्कृतविभागस्य आचार्याः अस्मद्गुरवः डॉक्टर राजेन्द्रकुमारमहाभागाः। अहम् अस्मि ऋषिराजपाठकः। अद्यतनकार्यक्रमस्य चर्चाविषयः वर्तते महर्षि वाल्मीकि रामायणे श्रीरामस्य आदर्शः इति विषयम् आश्रित्य अद्य आवाभ्यां चर्चा क्रियते। भूयो भूयः स्वागतं वर्तते सर्वेषां श्रोतॄणाम्। आचार्याः भवतामपि अत्र स्वागतम् अभिनन्दनं वर्तते। धन्यवादाः। यथा भवन्तः जानन्ति, अद्य वयं महर्षिणा वाल्मीकिना विरचितस्य रामायणस्य नायकस्य भगवतः श्रीरामचन्द्रस्य आदर्शान् अधिकृत्य चर्चां कुर्मः। भवन्तः भगवतः रामस्य आदर्शान् अत्र कृपया उद्घाटयन्तु। सर्वप्रथमस्तु अहं चिन्तये यत् अस्य ग्रन्थस्य नाम एव आदर्शः एव वर्तते। यतोहि रामायणं रामस्य अयनम् अत्र दिशारूपेण वर्तते। रामः समाजस्य जनानां कृते अपि एका दिशा निर्धारिता, सर्वेषां कृते भिन्नं भिन्नं मार्गदर्शनं वर्तते। तेषां सर्वेषां मार्गदर्शनम् अस्मिन् ग्रन्थे विद्यते। क्रमेण सह अहम् यदि वाञ्छामि तर्हि दर्शयामि यत् प्रथमस्तु रामः पुत्ररूपे कीदृशः आदर्शः अस्ति। यदा रामस्य पिता किमपि आदेशयति तर्हि रामः तत्र किमपि सिद्धान्तं शास्त्रं वा न विचारयति, केवलं पितुः आदेशः एव चिन्तयति। यतोहि पितुः आदेशः सर्वोपरि अस्ति। तत्र एकस्मिन् स्थले जावाली महर्षि तत्र रामं प्रति उक्तवान् वार्तालाप मध्ये, यतोहि भवान् यदि राजा भवितुम् अर्हति भरतस्य अनुरोधेन तर्हि तु कल्याणकारी भविष्यति। अतएव भरतस्य अनुरोधं स्वीकरोतु। परं तेन त्यक्तं, तेन कथितं यत् यतोहि भरतः सत्यं वदति, भवान् अपि आदेशयति, परं मम पितुः आदेशः मम कृते सर्वोपरि अस्ति। अनेन कारणेन तेषां निरादरं कथमपि न भवेत्। अतएव अहं वनवासं स्वीकरोमि, न तु राज्यम्। एतत्तु आदर्शः अस्ति। सम्प्रति अपि समाजे जनाः पदं कृते वा राज्यस्य कृते अथवा धनस्य कृते पितुः अपि त्यजति, आदेशं कथम्? यदि समाजे अनेन प्रकारेण आदर्शस्य स्थापनं भवेत् तर्हि कदाचारः अपि न सम्भवेत्। परिवारस्य सामञ्जस्य अपि सर्वत्र दृश्यन्ते। अतएव रामः केवलं पितुः आदेशं न स्वीकरोति, मातुः अपि आदेशं तथैव स्वीकरोति। अनेन कारणेन भवान् तत्र पश्यतु यत् कैकेय्याः यत् आदेशं भवति यत् रामः वनं गच्छेत्, तस्य उल्लङ्घनं कृते कथमपि कौसल्या किमपि केनापि आदेशं न करोति। यदि कौसल्यापि आदेशयति तर्हि तु दुविधा भविष्यति। अतएव एकः एव आदेशः स्वीकृतः, अन्यः आदर्शः। अतएव आदर्शः एकम् उचित मार्गमस्ति। यदि रामः स्थापयति आदर्शः तर्हि जनाः स्वयमेव अनुकुर्वन्ति। आचार्याः, भगवतः श्रीरामस्य व्यक्तिगतजीवने के आदर्शाः दृश्यन्ते? बहु सम्यक् प्रश्नः अस्ति। रामः आरम्भकाले एकः शिष्यरूपेण प्रतीयते। यदा रामः ब्रह्मचारीरूपेण शिष्यरूपेण कार्यं करोति तर्हि सर्वं विहाय पूर्णरूपेण ज्ञानार्जनमेव। अतएव तत् प्रतीयते यत् ज्ञानार्जनसमये किमपि अन्यं कार्यक्रमं न भवेत्। यदा ज्ञानस्य कृते भवति तदेव करणीयः। यदि रामः अन्यक्षेत्रे गच्छति तर्हि तदेव रूपं धारयति। यदि वनवासं गच्छति तर्हि तदेव रूपं धारयति। आचारं, व्यवहारं, भोजनं, शयनम् एतत् तु सर्वं तथैव कुर्वन्ति। यदि राजा भवति तर्हि राज्यः कथं भवेत्, प्रजा केन प्रकारेण जीवनयापनं कुर्वन्ति तदेव रामः अपि जीवनयापनं करोति। तर्हि राजा अनुभवति यत् प्रजा किम् अनुचरति, किम् अनुभवति। रामः यदि युद्धं करोति तर्हि एकः पराक्रमः अनेन रूपेण यदा शत्रुः केन प्रकारेण योजनां करोति तत्र तेन प्रकारेण सर्वा योजना तेन कृता। अतएव रामः
व्यक्तिगतरूपेण सर्वं वहति, यथा प्रकृतिः, समाजः, आचारः, स्थानम् अनुसरणं भवति। देशकालपरिस्थित्या परिस्थित्या। सर्वं वहति। सम्यक् सम्यक् भवान् वदति। आचार्याः भगवतः श्रीरामस्य भ्रातृप्रेम अपि आदर्शं स्थापयति। वयं साम्प्रतिके समये तस्य आदर्शस्य रूपं कथं निश्चिनुमः? एतदपि प्रश्नं सम्यक् अस्ति, बहु समीचीनं वर्तते यत् अद्य सर्वप्रथमं दृश्यते समाजे कि भ्रातृप्रेम न दृश्यते प्रायः। यतोहि जनाः युद्धं कुर्वन्ति, अपहरणं करोति धनस्य। परं रामः भ्रातृप्रेम प्रकटयति यत् यदि केन प्रकारेण अपि स्वस्यैव भ्राता राजा वहति, तर्हि राजा रामः तत्र प्रतिरोधं न करोति, युद्धं न करोति। तर्हि सर्वं विहाय भ्रातां प्रति चिन्तयति। भवान् तत्र चिन्तयतु यत् लक्ष्मणः यदि रामेण सह युद्धं करोति तर्हि तस्मिन्नेव काले प्रायः हतप्रायः अस्ति, मूर्छितः भवति। परं तं दृष्ट्वा रामः वदति यत् कि देशे देशे कलत्राणि, देशे देशे च बान्धवाः, तं तु देशं न पश्यामि यत्र भ्राता सहोदरः। रामस्य आदर्शः अस्ति यत्र सहोदरः भ्राता कुत्रापि न सम्भवति। अतएव सहोदरस्य कृते किमपि त्यागं करणीयम्। यदि त्यागशीलः आदर्शः रामस्य अस्ति अत्र भ्रातृसम्बन्धे, उचितमपि यदि भ्रातरं प्रति स्नेहः न वर्तते, कुण्ठा वर्तते, तर्हि तु परिणामद्वयं तत्र वाल्मीकिना उद्धृतं, यथा रावणविभीषणयोर्मध्ये, बालीसुग्रीवयोर्मध्ये। अतएव रामस्य भ्रातृभिः सह एकः सम्यक् आदर्शः अस्ति त्यागस्य, तत्र दृश्यते। बहु सम्यक् प्रतिपादनं भवद्भिः कृतं। साधु। प्रायेण वयं यदा आदर्शान् पश्यामः तदा प्राशासनिकम् आदर्शं प्रायेण न पश्यामः। परं भगवतः श्रीरामचन्द्रस्य आदर्शेषु प्राशासनिकः आदर्शः अपि श्रेष्ठतां भजते। तर्हि नृपरूपे प्राशासनिकाः आदर्शाः के इति विषये भवन्तः कथयन्तु। समीचीनं वर्तते यत् रामराज्यं प्रशस्ति, रामराज्यस्य उद्घोषणं भवति। तर्हि वाल्मीकिः वदति यत् रामः कीदृशः राजा आसीत्। तेन भणितं यत् रामो विग्रहवान् धर्मः, साधु सत्यपराक्रमः, राजा सर्वस्य लोकस्य, देवानामपि वासवः। धर्मः इत्युक्ते कथितुं शक्यते यत् कार्यस्य सम्पादनं। रामः यत् कार्यं सम्पादयति तस्य विग्रहरूपेण, मूर्तिरूपेण तं धारयति, सम्पादयति। अन्येषां कृते कार्यं न प्रक्षेपयति, पलायनं न करोति। अतएव किमपि कार्यं भवेत्, रामः तस्य आदर्शः अस्ति, अग्रे अस्ति। अनेन कारणेन तस्य अनुसरणं सर्वे कुर्वन्ति। अनेन धर्मस्य प्रतिरूपः। एकम् अन्यं तथ्यमस्ति यत् यदि राजा भवति तर्हि सम्पन्नः भवति, तेषां पार्श्वे सज्जनता न भवति। परं रामः प्रशासकः अपि अस्ति, सज्जनः अस्ति। यदि राजा सज्जनः भवेत् तर्हि प्रजानां संवादः सम्यक् भवति। रामः एकः पराक्रमी राजा आसीत्। यतोहि पराक्रमस्य अर्थः भवेत् कार्यक्रमस्य श्रेष्ठरूपेण वहनं, श्रेष्ठक्रमम्। अनेन राजा यदि रामः अस्ति तर्हि श्रेष्ठरूपेण कार्यस्य वहनं करोति। यत् किमपि श्रेष्ठमार्गं भवेत्, श्रेष्ठबलं भवेत्, तेन कारणेन रामस्य राज्यस्य अतीव सुरक्षा जायते। तत्र कोऽपि दस्युः नासीत्। उक्तं यत् राजा सर्वस्य लोकस्य, लोकमध्ये मुख्यरूपेण प्रजा गण्यन्ते, परं लोकमध्ये समग्रव्यवहारम् आगच्छन्ति। किमर्थं? यदा नद्यः, पर्वताः, वनानि, पशवः, ते सर्वे प्रजाः एव सन्ति। अतएव राजा चिन्तयति यत् सर्वेषां रक्षणं, सर्वेषां वर्धनं, सर्वेषां समायोजनं भवेत्। राजा रामः तेषां सर्वेषां चिन्तां वहति। अतएव राजा रामः आदर्शः। अद्यापि आवश्यकता वर्तते यत् अस्माकं देशे अपि नद्यः प्रदूषिताः, वनानि छिद्यन्ते, मार्गाणि अपि दूष्यन्ते, पर्वताः अपि भिद्यन्ते। यतोहि राजा तानि सर्वाणि प्रजाः न स्वीकुर्वन्ति। यदि स्वीकरोति तर्हि तेषां संरक्षणं भवेत्। यतो अद्यापि रामः तमनुरूपेण भवेत्, आदर्शः अस्ति। मान्याः, अयं तावत् अग्रिमः प्रश्नः मे वर्तते यत् संसाधनजातं प्रति भगवतः श्रीरामस्य कथं, केन प्रकारेण दृष्टिः वर्तते?
अहं मन्ये यत् राजा रामः आदर्शः अनेन रूपेण अस्ति अत्र अस्मिन् क्षेत्रे संसाधनं तु केवलं साधनरूपे स्वीकरोति, स्वयं साधनरूपे न भवति तत्र। आम् यतोहि यदा रामस्य समक्षे राजा भवितुम् उपायः रचति भर्ता अपि जावाहली अपि, तर्हि रामः न स्वीकरोति। यदि महर्षि जावाली कथयति यत् कि भरतस्य अनुरोधं स्वीकरोतु भवान्, आम् राजा भवतु, यदि भवान् राजा भविष्यति तर्हि प्रजानां कल्याणं भविष्यति। परं रामः वदति यत् कि नैव लोभात् न मोहात् न वाचा अज्ञानात् तमोऽस्मिन् तन्नुतः सेतुं सत्यस्य भेत्स्यामि गुरोः सत्य प्रतिस्रवः। गुरोः प्रतिस्रवः सत्यम् आचरणम्। अहं न तु लोभात् त्यजामि न मोहात् त्यजामि न अज्ञानेन। यतोहि संसाधनस्य महत्त्वं तेषां कृते नास्ति। रामः केवलं प्रशासनस्य महत्त्वं वहति। संसाधनं तु केवलं साधनरूपे अस्ति। तर्हि साधकः संसाधनस्य उपायं स्वीकरोति। रामः अपि तदेव आचरति। भवान् अपि अद्य पश्यतु, अद्य ये केचन प्रशासकाः सन्ति ते केवलं संसाधनस्य उपायरूपेण माध्यमरूपेण कुर्वन्ति। ते तस्य भोगम् अतिशयं न करोति। एकम् अन्यं तथ्यमपि भवान् पश्यतु यत् तत्र उक्तं न काले म्रियते कश्चित् न व्याधिः प्राणिनां तथा नानर्थो विद्यते कश्चित् रामे राज्ये प्रशासति। अनेन कारणेन रामः आदर्शः प्रतीयते यत् कि रामस्य राज्ये भोजनस्य अभावः न दृश्यते। तर्हि अन्नस्य सम्पन्नता आसीत् तस्मिन् काले। प्रजा मध्ये कोऽपि रोगः अपि रोगेण कस्यापि मृत्युः न भवति। तर्हि वैद्यव्यवस्था आसीत् सम्यक् रूपेण। एतत्तु कथं राजा अपि अनेन क्रियते। अकाले न म्रियते कश्चित्। अकालः कथं भवति? बुभुक्षया जनाः व्याधिभिः म्रियते। यदि राजा तस्य ध्यानं करोति तर्हि न तु व्याधि भवति, व्याधि भवति अपि तर्हि सम्यक् समाधानमपि भवति। अनेन रूपेण रामः एकः आदर्शः प्रतीयते। वयं समग्ररूपेण कथयितुं शक्नुमः यत् भगवान् श्रीरामः संसाधनजातं साधनम् एव मन्यमानः, विनयसम्पन्नः, भ्रातृप्रेमी, विविधरूपेण स्वादर्शान् स्थापयति। सम्यक्। प्रियश्रोतारः, सम्प्रति भवन्तः शृण्वन्ति स्म अस्माकं गुरुभिः डॉक्टर राजेन्द्रकुमार महोदयैः सह इमां चर्चां महर्षिवाल्मीकिरामायणे श्रीरामस्य आदर्शः इति विषयाम्। इदानीम् अयं कार्यक्रमः संस्कृतसौरभस्य अत्रैव पर्यवसीयते। नमोऽस्तु, धन्यवादाः, नमस्काराः।